शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे। गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। स जयति सिन्धुरवदनो देवो यत्पादपङ्कजस्मरणं वासरमणिरिव तमसां राशिनाशयति विघ्ननाम्। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजानना वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः। षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा। संग्रामे संकटे चैव विघ्नस्तस्य न जायते विघ्नध्वान्तनिवारणैक तरणिर्विघ्नाटवी हव्यवाट्। विघ्नव्याळकुलस्य मत्तगरुडो विघ्नेभ पञ्चानना विघ्नोत्तुङ्गगिरिप्रभेदन प्रविर्विघ्नाब्धिकुम्भोद्भवो। विघ्नघौघघनप्रचण्ड पवनो विघ्नेश्वर पातु माम्। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे। गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। स जयति सिन्धुरवदनो देवो यत्पादपङ्कजस्मरणं वासरमणिरिव तमसां राशिनाशयति विघ्ननाम्। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजानना वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः। षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा। संग्रामे संकटे चैव विघ्नस्तस्य न जायते विघ्नध्वान्तनिवारणैक तरणिर्विघ्नाटवी हव्यवाट्। विघ्नव्याळकुलस्य मत्तगरुडो विघ्नेभ पञ्चानना विघ्नोत्तुङ्गगिरिप्रभेदन प्रविर्विघ्नाब्धिकुम्भोद्भवो। विघ्नघौघघनप्रचण्ड पवनो विघ्नेश्वर पातु माम्। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत्
सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् स जयति सिन्धुरवदनो देवो यत्पादपङ्कजस्मरणं वासरमणिरिव तमसां राशीनाशयति विघ्ननाम् सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजानना वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते विघ्नध्वान्तनिवारणैक तरणिर्विघ्नाटवी हव्यवाट् विघ्नव्याळकुलस्य मत्तगरुडो विघ्नेभ पञ्चानना विघ्नोत्तुङ्गगिरिप्रभेदन प्रविर्विघ्नाब्धिकुम्भोद्भवो विघ्नघौघघनप्रचण्ड पवनो विघ्नेश्वर पातु माम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् स जयति सिन्धुरवदनो देवो यत्पादपङ्कजस्मरणं वासरमणिरिव तमसां राशीनाशयति विघ्ननाम् सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजानना वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते विघ्नध्वान्तनिवारणैक तरणिर्विघ्नाटवी हव्यवाट् विघ्नव्याळकुलस्य मत्तगरुडो विघ्नेभ पञ्चानना विघ्नोत्तुङ्गगिरिप्रभेदन प्रविर्विघ्नाब्धिकुम्भोद्भवो विघ्नघौघघनप्रचण्ड पवनो विघ्नेश्वर पातु माम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम्
अनेकदं तं भक्तानाम् एकदन्तमुपास्महे गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् स जयति सिन्धुरवदनो देवो यत्पादपङ्कजस्मरणं वासरमणिरिव तमसां राशीनाशयति विघ्ननाम् सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजानना वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते विघ्नध्वान्तनिवारणैक तरणिर्विघ्नाटवी हव्यवाट् विघ्नव्याळकुलस्य मत्तगरुडो विघ्नेभ पञ्चानना विघ्नोत्तुङ्गगिरिप्रभेदन प्रविर्विघ्नाब्धिकुम्भोद्भवो विघ्नघौघघनप्रचण्ड पवनो विघ्नेश्वर पातु माम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् स जयति सिन्धुरवदनो देवो यत्पादपङ्कजस्मरणं वासरमणिरिव तमसां राशीनाशयति विघ्ननाम् सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजानना वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते विघ्नध्वान्तनिवारणैक तरणिर्विघ्नाटवी हव्यवाट् विघ्नव्याळकुलस्य मत्तगरुडो विघ्नेभ पञ्चानना विघ्नोत्तुङ्गगिरिप्रभेदन प्रविर्विघ्नाब्धिकुम्भोद्भवो विघ्नघौघघनप्रचण्ड पवनो विघ्नेश्वर पातु माम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे
गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् स जयति सिन्धुरवदनो देवो यत्पादपङ्कजस्मरणं वासरमणिरिव तमसां राशीनाशयति विघ्ननाम् सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजानना वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते विघ्नध्वान्तनिवारणैक तरणिर्विघ्नाटवी हव्यवाट् विघ्नव्याळकुलस्य मत्तगरुडो विघ्नेभ पञ्चानना विघ्नोत्तुङ्गगिरिप्रभेदन प्रविर्विघ्नाब्धिकुम्भोद्भवो विघ्नघौघघनप्रचण्ड पवनो विघ्नेश्वर पातु माम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् स जयति सिन्धुरवदनो देवो यत्पादपङ्कजस्मरणं वासरमणिरिव तमसां राशीनाशयति विघ्ननाम् सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजानना वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते विघ्नध्वान्तनिवारणैक तरणिर्विघ्नाटवी हव्यवाट् विघ्नव्याळकुलस्य मत्तगरुडो विघ्नेभ पञ्चानना विघ्नोत्तुङ्गगिरिप्रभेदन प्रविर्विघ्नाब्धिकुम्भोद्भवो विघ्नघौघघनप्रचण्ड पवनो विघ्नेश्वर पातु माम्। इति श्रीगणपतिवन्दनं सम्पूर्णम्।